reciting 140 most important verses from the Bhagavad Gita for memorization, dedicated to His Divine Grace A.C. Bhaktivedanta Swami Prabhupada and His Holiness Jayapataka Swami Maharaj. Shri Bhagavanuvacha Kutastva Kashmalam Idam Vishame Samupasthitam Anaryajushtama Akirti Karam Arjuna Karpanya Svabhavah Pritchami Tvam Dharma Sammudachetaah Yacchayyah Syan Bruhi Tanme Shishyasteham Shadimam Tvam Prapannam. Shri Bhagavanuvacha Ashochananvashochastvam Prajnavadamscha Bhashase Gatasuna Gatasumscha Nanushochanti Panditaah Natvevaham Chatunasam Natvam Neme Janadipaah Nachaiva Nabhavishyamaha Sarve Vayamatah Param Dehinosmin Yata Dehe Kaumaram Yauvanam Jara Tatha Dehantara Praptir Dhirastatra Na Muhyati Matra Sparshastu Kaunteya Shitoshna Sukha Dukkadaha Agamapayino Nityas Tam Stitikshasva Bharata Yam Hina Vyatayantyete Purusham Purusharshabha Samadukha Sukham Dhiram Somritatvaya Kalpate Nasato Vidyate Bhavo Nabhavo Vidyate Satah Ubayorapi Drishtvantas Tvanayostatvadarshibhihi Avinashi tu tadvidhi Yena sarvam idam tatam Vinasham avyayasyasya Na kaschit kartumarhati Antavanta ime deha Nityasyoktah sharirinah Anashino aprameyasya Tasmad yudhyasva bharata Na jayate mriyate va kadachin Nayam bhutva bhavita va na bhuyah Ajo nityah shashvatoyam purano Na hanyate hanyamane sharire Vasamsi jirnani yata vihaya Navani grihnati naroparani Tatha sharirani vihaya jirnani Anyani samyati navani dehi Nainam chindanti shastrani Nainam dahati pavakah Na chainam kledayantyapo Na shoshayati marutah Jatasya hi dhruvo mrityur Dhruvam janma mritasya cha Tasmad apariharyerthe Natvam shochitumarhasi Sukha dukkhe same kritva Labha labhau jaya jayo Tato yudhyaya yujyasva Naivam papam avapsyasi Neha vikramanaśosti Pratyavayo na vidyate Swalpamapyasya dharmasya Trayate mahato bhayat Vyavasayatmika buddhir Ekeha kurunandana Bahushakahyanantascha Buddhayo avyavasayinam Bhogaishvarya prasaktanam Tayapahritachetasam Vyavasayatmika buddhihi Samadhau na vidhiyate Traigunya vishaya veda Nistraigunyo bhavarjuna Nirdvandvo nityasattvastho Niryoga kshema atmavan Karmanyevadhikaraste Ma phaleshu kadachana Ma karma phalaheturbhur Ma te sangostva karmani Vishaya vinivartante Niraharasya dehinah Rasavarjam rasopyasya Param drishtva nivartate Dhyayato vishayan pumsah Sangasteshupajayate Sangat sanjayate kamah Kamat krodho abhijayate Krodhat bhavati sammohah Sammohat smriti vibhramah. स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति। यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धनः। तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर। यज्ञशिष्टाशिनः सन्तो मुच्यन्ते सर्वकिल्बिषैः। भुञ्जते ते त्वगहं पापा ये पचन्त्यात्मकारणात्। अन्नाद् भवन्ति भूतानि पर्जन्यादन्नसम्भवः। यज्ञाद् भवति पर्जन्यो यज्ञकर्म समुद्भवः। यद्यदाचरति श्रेष्ठस्तद्दद् एवेतरो जनः। स यत्प्रमाणं कुरुते लोकस्तदनुवर्तते। प्रकृतेः क्रियमाणानि गुणैः कर्माणि सर्वशः। अहङ्कारविमूढात्मा कर्ताहम् इति मन्यते। मयि सर्वाणि कर्माणि संयस्याध्यात्मचेतसा। निराशिर्निर्ममो भूत्वा युध्यस्व विगतज्वरः। श्रीभगवानुवाच। काम एष क्रोध एष रजोगुणसमुद्भवः। महाशनो महापाप्मा विद्येनं ह्यवैरिणम्। श्रीभगवानुवाच। इमं विवस्वते योगं प्रोक्तवानहमव्ययम्। विवस्वान्मनवे प्राह मनुरिक्ष्वाकवे ब्रवीत्। एवं परम्परा प्राप्तम् इमं राजर्षयो विदुः। स काले नेह महता योगो नष्टः परन्तप। स एवायं मया तेद्य योगः प्रोक्तः पुरातनः। भक्तोऽसि मे सखा चेति रहस्यं हि एतदुत्तमम्। श्रीभगवानुवाच। बहूनि मे व्यतीतानि जन्मानि तव चार्जुन। तान्यहं वेद सर्वाणि न त्वं वेद परन्तप। अजोऽपि सन् अव्ययात्मा भूतानाम् ईश्वरोऽपि सन्। प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया। यदा यदा हि धर्मस्य ग्लानिर्भवति भारत। अभ्युत्थानम् अधर्मस्य तदात्मानं सृजाम्यहम्। परित्राणाय साधूनां विनाशाय च दुष्कृतां। धर्मसंस्थापनार्थाय सम्भवामि युगे युगे। जन्म कर्म च मे दिव्यम् एवं यो वेति तत्त्वतः। त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन। वीतरागभयक्रोधा मन्मया मामुपाश्रितः। बहवो ज्ञानतपसा पूता मद्भावमागतः। ये यथा मां प्रपद्यन्ते तां तथैव भजाम्यहम्। मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः। चातुर्वर्ण्यं मया सृष्टं गुणकर्मा विभागशः। तस्य कर्तारमपि मां विद्यकर्तारमव्ययम्। न मां कर्माणि लिम्पन्ति न मे कर्मफले स्पृशा। इति मां योऽभिजानाति कर्मभिर्न स बध्यते। तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया। उपदिक्षन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः। यज्ञात्वा न पुनर्मोहम् एवं यास्यसि पाण्डवा। येन भूत्यान्यशेषाणि द्रक्ष्यस्यात्मन्यथो मयि। विद्याविनयसम्पन्ने ब्राह्मणे गविहस्तिनि। शुनि चैव श्वपाके च पण्डिताः समदर्शिनः। ये हि सम्पर्शजा भोगा दुःखयोनय एव ते। आद्यन्तवन्तः कौन्तेय न तेषु रमते बुधः। भोक्तारं यज्ञतपसां सर्वलोकमहेश्वरं। सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिं रक्षति। श्रीभगवानुवाच अनाश्रितः कर्मफलं कार्यं कर्म करोति यः स सन्न्यासी च योगी च न निरग्निर्न चाक्रियः। बन्धुरात्मात्मनस्तस्य येनात्मैवात्मना जितः अनात्मनस्तु शत्रुत्वे वर्तेतात्मैव शत्रुवत्। युक्ताहारविहारस्य युक्तचेतस कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः। स निश्चयेन योक्तव्यो योगो अनिर्भिन्न चेतसा संकल्प प्रभवान् कामांस् त्यक्त्वा सर्वामचेतसः। मनसैवेन्द्रियग्रामं विनियम्य समन्ततः। चञ्चलं हि मनः कृष्ण प्रमाथि बलवत्तृणम् तस्याहं निग्रहं मन्ये वायोरिव सुदुष्करम्। श्रीभगवानुवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येन च गृह्यते। प्राप्य पुण्यकृतां लोकान् उष्ठित्वा शाश्वतीः समाः शुचीनां श्रीमतां गेहे योगभ्रष्टो विजायते। योगिनामपि सर्वेषां मत्कतेनन्तरात्मना श्रद्धावान् भजते यो मां समे युक्तातमो मतः। श्रीभगवानुवाच मय्यासक्तमनः पार्थ योगं युञ्जन्मदाश्रयः असंशयं समग्रं मां यथा ज्ञास्यसि तच्छृणु। मनुष्याणां सहस्रेषु कश्चित् यतति सिद्धये यततामपि सिद्धानां कश्चिन्मां वेति तत्त्वतः। भूमिरापो नलो वायुः खं मनो बुद्धिरेव च अहङ्कार इतीयं मे भिन्ना प्रकृतिरष्टधा। अपरेयं मितस्त्वन्यां प्रकृतिं विधि मे परां जीवभूतां महाबाहो ययेदं धार्यते जगत्। एतद्योनीनि भूतानि सर्वाणीत्युपधारया अहं कृष्णस्य जगतः प्रभवः प्रलयस्तथा। मतः परतरं नान्यत् किञ्चिदस्ति धनञ्जय मयि सर्वम् इदं प्रोतं सूत्रे मणिगणा इव। रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूर्ययोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु। बीजं मां सर्वभूतानां विधि पार्थ सनातनम् बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहम् बलं बलवतां चाहं कामरागाविवर्जितम् धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभा। त्रिभिर्गुणमयैर्भावैर्मेभिः सर्वमिदं जगत् मोहितं नाभिजानाति मामेभ्यः परमव्ययम्। दैवी हि एषा गुणमयी मम माया दुरत्यया मामेव ये प्रपद्यन्ते मायामेतां तरन्ति ते। न मां दुष्कृतिनो मूढाः प्रपद्यन्ते नराधमाः माययापहृतज्ञाना आसुरं भावमाश्रिताः। चतुर्विधा भजन्ते मां जनाः सुकृतिनोऽर्जुन आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभा। बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति समहात्मा सुदुर्लभः। कामैस्तैस्तैर्हृतज्ञानाः प्रपद्यन्ते देवताः तं तं नियममास्थाय प्रकृत्या नियतः स्वया। अन्तवत्तु फलं तेषां तद्भवति अल्पमेधसां। देवान् देवयजो यान्ति मद्भक्ता यान्ति मामपि। अव्यक्तं व्यक्तिमापन्नं मन्यते मामबुद्धयः परं भावम् अजानन्तो ममाव्ययम् अनुत्तमम्। नाहं प्रकाशः सर्वस्य योगमाया समावृतः। मूढोऽयं नाभिजानाति लोको मामजमव्ययम्। वेदाहं समतीतानि वर्तमानानि चार्जुन भविष्यानि च भूतानि मां तु वेद न कश्चन। इच्छाद्वेषसमुत्थेन द्वन्द्वा मोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप। येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ता भजन्ते मां दृढव्रताः। अन्तकाले च मामेव स्मरन् मुक्त्वा कलेवरं यः प्रयाति समद्भावं याति नास्त्यत्र संशयः। यं यं वापि स्मरन् भावं त्यजत्यन्ते कलेवरं तं तमेवैति कौन्तेय सदा तद्भावभावितः। तस्मात् सर्वेषु कालेषु मामनुस्मरयुत्य च मय्यर्पितमनो बुद्धिर्मामे वैश्यस्य संशयः। मामुपेत्य पुनर्जन्म दुःखालयं अशाश्वतं नाप्नुवन्ति महात्मानः संसिद्धिं परमां गताः। आब्रह्मभुवनालोकाः पुनरावर्तिनोऽर्जुन मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते। सहस्रयुगपर्यन्तम् अहर्यद्ब्रह्मणो विदुः रात्रिं युगः सहस्रान्तां तेहोराथा विदो जनाः। भूतग्रामः स एवायं भूत्वा भूत्वा प्रलीयते रात्यागमेवशः पार्थ प्रभवत्यहरागमे। परस्तस्मात्तु भावोऽन्यो व्यक्तो व्यक्तात् सनातनः यः स सर्वेषु भूतेषु नश्यत्सु न विनश्यति। अव्यक्तोऽक्षर इति युक्तस्तमाहुः परमां गतिं यं प्राप्य न निवर्तन्ते तत्ताम परमं मम। श्रीभगवानुवाच इदं तु ते गुह्यतमं प्रवक्ष्याम्यनसूयवे ज्ञानं विज्ञानसहितं यज्ञात्वा मोक्षयसे शुभात्। राजविद्या राजगुह्यं पवित्रम् इदमुत्तमं प्रत्यक्षावगमं धर्म्यं सुसुखं कर्तुमव्ययम्। अश्रद्दधानाः पुरुषा धर्मस्यास्य परन्तप अप्राप्य मां निवर्तन्ते मृत्युसंसारवर्त्मनि। मया ततमिदं सर्वं जगदव्यक्तमूर्तिना मत्स्थानि सर्वभूतानि न चाहं तेष्वस्थितः। मयाध्यक्षेन प्रकृतिः सूयते सचराचरं हेतुनानेन कौन्तेय जगद्विपरिवर्तते। अवजानन्ति मामूढा मानुषं तनुमाश्रितं परं भावम् अजानन्तो मम भूता महेश्वरम्। मोघाशामोघकर्माणो मोघज्ञानाविचेतसः राक्षसीं आसुरीं चैव प्रकृतिं मोहिनीं श्रिताः। महात्मानस्तु मां पार्थ दैवीं प्रकृतिमाश्रिताः भजन्त्यनन्यमनसो ज्ञात्वा भूतादिमव्ययम्। सततं कीर्तयन्तो मां यतन्तश्च दृढव्रताः नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते। अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। यान्ति देवव्रता देवान् पितॄन् यान्ति पितृव्रताः भूतानि यान्ति भूतेज्या यान्ति मद्याजिनोऽपि माम्। पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं भक्त्युपहृतम् अश्नामि प्रयतात्मनः। यत्करोषि यदश्नासि यज्जुहोषि ददासि यत् यत्तपस्यसि कौन्तेय तत्कुरुष्व मदर्पणम्। समोऽहं सर्वभूतेषु न मे द्वेष्योऽस्ति न प्रियः। ये भजन्ति तु मां भक्त्या मयि ते तेषु चाप्यहम्। अपि चेत्सु दुराचारो भजते मामनन्यभाक् साधुरेव समन्तव्यः सम्यग् व्यवसितो हि सः। क्षिप्रं भवति धर्मात्मा शाश्वच्छान्तिं निगच्छति। कौन्तेय प्रतिजानीहि न मे भक्तः प्रणश्यति। मां हि पातव्यपाश्रित्य येऽपि स्युः पापयोनयः स्त्रियो वैश्यास्तथा शूद्रास्तेऽपि यान्ति परां गतिम्। मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु। मामे वैश्यसि युक्त्वैवम् आत्मानं मत्परायणः। एतां विभूतिं योगं च मम यो वेति तत्त्वतः सोऽविकल्पेन योगेन युज्यते नात्र संशयः। अहं सर्वस्य प्रभवो मतः सर्वं प्रवर्तते इति मत्वा भजन्ते मां बुधा भावा समन्विताः। मच्चित्ता मद्गता प्राणा बोधयन्तः परस्परं कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च। तेषां सततयुक्तानां भजन्तां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयान्ति ते। तेषामेवानुकम्पार्थम् अहमज्ञानजं तमः नाशयामात्मभावस्थो ज्ञानदीपेन भास्वता। अर्जुन उवाच। परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यम् आदिदेवम् अजं विभुम्। आहुस्त्वां ऋषयः सर्वे देवर्षिर्नारदस्तथा असितो देवलो व्यासः स्वयं चैव ब्रवीषि मे। यद्यद्विभूतिमत्सत्त्वं श्रीमदूर्जितमेव वा तत्तदेवावगच्छत्वं मम तेजोऽंशसम्भवम्। क्लेशोऽधिकरतस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देहवद्भिरवाप्यते। क्षेत्रज्ञं चापि मां विद्धि सर्वक्षेत्रेषु भारत। क्षेत्रक्षेत्रज्ञानोर्ज्ञानं यत्तज्ज्ञानं मतं मम। इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च जन्म मृत्यु जरा व्याधि दुःखदोषानुदर्शनम्। कार्यकारणकर्तृत्वे हेतुः प्रकृतिरुच्यते। पुरुषः सुखदुःखानां भोक्तृत्वे हेतुरुच्यते। पुरुषः प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान्। कारणं गुणसङ्गोऽस्य सदसद्योनिजन्मसु। सर्वयोनिषु कौन्तेय मूर्तयः सम्भवन्ति याः तासां ब्रह्म महद्योनिरहं बीजप्रदः पिता। ऊर्ध्वं गच्छन्ति सत्त्वस्था मध्ये तिष्ठन्ति राजसाः जघन्यगुणवृत्तिस्था अधो गच्छन्ति तामसाः। मां च यो व्यभिचारेण भक्तियोगेन सेवते सगुणान् समतीत्यैतान् ब्रह्मभूयाय कल्पते। ब्रह्मणो हि प्रतिष्ठानम् अमृतस्याव्ययस्य च शाश्वतस्य च धर्मस्य सुखस्यैकान्तिकस्य च। निर्माणमोहाजितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वैर्विमुक्ता सुखदुःखसंज्ञैर्गच्छन्त्यमूढाः पदमव्ययं तत्। न तद्भाष्यते सूर्यो न शशाक्नो न पावकः। यद्गत्वा न निवर्तन्ते तद्धाम परमं मम। ममैवांशो जीवलोके जीवभूतः सनातनः। मनः षष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति। सर्वस्य चाहं हृदि सन्निविष्टो मतः स्मृतिर्ज्ञानम् अपोहनं च। वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृत् वेदविद् एव चाहम्। प्रवृत्तिं च निवृत्तिं च जना न विदुरासुराः। न शौचं नापि चाचारो न सत्यं तेषु विद्यते। असत्यम् अपरिष्टं ते जगदाहुरनीश्वरम्। अपरस्परसम्भूतं किं मन्यत् कामहैतुकम्। एतां दृष्टिम् अवष्टभ्य नष्टा मानोऽल्पबुद्धयः। प्रभवन्त्युग्रकर्माणः क्षयाय जगतो हिताः। तानहं द्विष्टः क्रूरान् संसारेषु नराधमान्। क्षिपाम्यजस्रम् अशुभान् आसुरीष्वेव योनिषु। शमोदमस्तपः शौचं क्षान्तिरार्जवमेव च। ज्ञानं विज्ञानमास्तिक्यं ब्रह्म कर्म स्वभावजम्। कृषिगोरक्ष्यवाणिज्यं वैश्यकर्म स्वभावजम्। परिचर्यात्मकं कर्म शूद्रस्यापि स्वभावजम्। ब्रह्मभूतप्रसन्नात्मा न शोचति न काङ्क्षति। समसर्वेषु भूतेषु मद्भक्तिं लभते परम्। भक्त्या मामभिजानाति यावान् याश्चास्मि तत्त्वतः। ततो मां तत्त्वतो ज्ञात्वा विशते तद् अनन्तरम्। चेतसा सर्वकर्माणि मयि सन्न्यस्य मत्परः। बुद्धियोगम् उपाश्रित्य मच्चित्तः सततं भव। ईश्वरः सर्वभूतानां हृद्देशेऽर्जुन तिष्ठति। ब्रह्मामयन् सर्वभूतानि यन्त्रारूढानि मायया। मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु। मामैवैष्यसि सत्यं ते प्रतिजाने प्रियोऽसि मे। सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज। अहं त्वां सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः। य इदं परमं गुह्यं मद्भक्तेष्वभिधास्यति। भक्तिं मयि परां कृत्वा मामेवैष्यति संशयः। न च तस्मान्मनुष्येषु कश्चिन्मे प्रियकृत्तमः। भविता न च मे तस्मात् अन्यः प्रियतरो भुवि। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः। तत्र श्रीर्विजयो भूतिर्ध्रुवा नीतिर्मतिर्मम।